शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि अतः स्वामाराध्यं हरिहरविरञ्चादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृतपुण्यप्रभवति तनीयां सम्पांसुं तव चरणपङ्केरुहभवम् विरञ्चि सञ्चिन्वन् विरचयति लोकानविकलान् महच्चेनं गौरीपदमपि सहस्रेण शिरसाम् हरः संशुद्धैनं भजति वसितो दूलनविधिम् अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्यस्तवकमकरन्दश्रुतिझरी दरिद्राणां चिन्तामणिगुणनिका जन्मजलधौ निमग्नानां दंष्ट्रामुररिपुवरास्यवती तदन्यापानिभ्यामभयवरदो दैवतगणः कमलेकानैवासि प्रकटितवराभीत्यभिनया मया दातुं फलमपि च वाञ्छासमधिकम् शरण्ये लोकानां तव हि चरणावेव निपुणौ हरिस्वामाराध्य प्रणतजन सौभाग्यजननी पुराणारी भूत्वा पुररिपुमपि क्षोभमनयेत् स्मरोऽपि त्वां नत्वा रतिनयनलेहेन वपुषा मुनीनामुत्यन्तः प्रभवति मोहाय महताम् धनुपौष्पं मौरी मधुकरमयी पञ्चविशिखाः वसन्तः सामन्तो मलयमरुदामोदरः तदापेकः सर्वं हिमगिरिसुते कामपितुराङ्गाब्दे लब्ध्वा जगदिदमनङ्गो विजयते अनत्वाञ्छीदामा करिकलवकुम्भस्तनलता परिक्षीणा मध्ये परिणत शरच्चन्द्रवदना धनुर्बाणां पाशं शृणिमपि ददाना करतलैः पुरस्तादास्ताङ्गुरमुरमयुरावो पुरुषिका सुधा सिन्धोर्मध्ये सुरविटपि वाटी परिवृते मणिद्वीपे नीपोपवनवति चिन्तामणिकुले शिवाकारे मञ्चे परमशिवपर्यन्तनिलया भजन्ति त्वां धन्या कविजनकानन्दहरे मणिमूलाधारे कमपि मणिपूरे उदकम् स्वादिष्ठाने हृदमर्तमाकाशमुपरि मनोऽपि भ्रूमध्ये सकलमपि विद्वा कुलपदम् सहस्रारे पद्मे सहरहसि विद्या विहरसे सुधाधारसारै चरणयुगलान्तर्विगलितै प्रपञ्चं सिञ्चन्ति पुनरविरसां नायमहसा अवाप्या स्वामिं भूमिं जगनिमध्युष्टवलयम् समात्मानां कृत्या स्वपिशिकुलकुण्डे कुहरिणि चतुर्भिः शिवयुवतिः पञ्चभिरपि प्रगतिपन्ना विष्णुरपि मूलप्रकृतिः चतुर्चात् वसुधश्रीकला श्रीदलया विवेकाभिस्सातं तव शरणको नापरिणतम् तदीयादार्यं तुलिनगिरिकन्ये तुलयितुम् कवीन्द्राकल्पन्ते कदमपि विरञ्चि प्रभुतया यदामरलनायान्ति विमसा गिरीशसायुज पदवीं नरं वर्गीयाशं नयनविरसं धर्मसुजडम् तवापाङ्गालोके पतितमनुतावन्ति शतशः गलद्वाने वन्दे